costume. They were fun. पूर्वं रामतपोवनाभिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणम् वालीनिग्रहणं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्धि रामायणम्। हे बालाः, रामायणस्य तृतीये भागे वयं रामः कौसल्या-दशरथयोः पुत्रः कथं जातः इति दृष्टवन्तः खलु? अद्य वयं दशरथः शापग्रस्तः कथं जातः इति पश्यामः। अस्तु वा? बहुपूर्वं भरतखण्डस्य उत्तरभागे सरयूनदीतटे कोसलः इति नामकं राज्यमासीत्। कोसलराज्यस्य राजधानी भवति अयोध्या। अस्याः अयोध्यानगर्याः राजा दशरथः भवति स्म। तस्य मन्त्री सुमन्त्रः, पुरोहितः महर्षिवसिष्ठः च दशरथस्य कृते शासने साहाय्यं कुर्वन्ति स्म। अस्य दशरथस्य कौसल्या, सुमित्रा, कैकेयी इति तिस्रः पत्न्यः आसन्। तत्रत्यः प्रजाः दशरथस्य शासने सुखेन जीवनयापनं कुर्वन्ति स्म। विवाहात् परं बहूनि वर्षाणि जातानि चेदपि तस्य दशरथस्य पुत्रोत्पत्तिः नासीत्। एकवारं सः आखेटार्थं वनं प्रति गतवान्। अन्यत्र श्रवणकुमारः इति बालकः आसीत्। तस्य पितरौ अन्धौ आस्ताम्। सः पित्रोः सेवां बहु श्रद्धया करोति स्म। एकस्मिन् दिने श्रवणस्य पिता वदति, आवां तीर्थयात्रां प्रति गन्तुम् इच्छावः, अतः भवान् कृपया नयतु इति उक्तवान्। तदा श्रवणकुमारः अस्तु इति अङ्गीकृतवान्। किन्तु पितरौ अन्धौ स्तः, चलितुं तु न शक्नुतः। इति कारणात् सः वंशवृक्षस्य एकां तुलां निर्मितवान्। एकस्मिन् कण्डोले पिता उपविशति, अपरस्मिन् कण्डोले माता उपविशति। अनन्तरं सः श्रवणकुमारः तुलां भुजे संस्थाप्य नयति। एवं रीत्या अयोध्यायाः समीपे एकं वनमासीत्। सर्वे प्राप्तवन्तः। तदा पित्रोः पिपासा जाता। श्रवणस्य समीपे तौ वदतः, कृपया घटे जलमानयतु, पिपासा अस्ति इति। तदा श्रवणकुमारः अस्तु इति उक्त्वा घटं स्वीकृत्य तत्रैव समीपे तडागः आसीत्, तत्र गतवान्। तस्मिन्नेव समये राजा दशरथः तत्र आखेटार्थम् आगतवान् आसीत्। श्रवणः अत्र तडागे घटेन जलं पूरयितुम् आरब्धवान्। तदा गुडुगुडु गुडुगुडु इति शब्दः आगतः जलपूरणवेलायां। तं शब्दं श्रुत्वा दशरथः चिन्तयति, प्रायः अत्र हरिणः जलं पिबन् अस्ति, अतः अहं
बाणं त्यजामि इति सः दशरथः बाणं त्यजति। किन्तु तत्र तु श्रवणः जलं पूरयन्नासीत्, तस्य वक्षसि बाणः लगति। श्रवणस्य वेदना जाता, व्रणः जातः। उच्चैः आक्रोशं कृत्वा तत्रैव श्रवणः पतितः। तस्य शब्दं श्रुत्वा दशरथः आगत्य पश्यति, अत्र तु हरिणः नास्ति, एषः तु लघुबालकः अस्ति कश्चन इति तस्य भीतिः जायते, खिन्नतापि जायते। तदनन्तरं श्रवणस्य समीपे पृच्छति, किं जातं, भवान् कः इति। तदा श्रवणः, अहं जलमानेतुम् अत्र तडागं प्रति आगतवान् आसम्, मम पितरौ तु तत्र स्तः, पिपासया तौ उपविष्टवन्तौ स्तः, अतः कृपया तयोः कृते जलं ददातु इति वदति। उक्त्वा मरणं प्राप्नोति। दशरथः पश्चात्तापेन खिन्नः भूत्वा च श्रवणस्य पितुः समीपे गच्छति, तयोः कृते जलं ददाति। तदा तौ हस्तस्पर्शेन ज्ञास्यन्ति, एषः तु मम पुत्रः नास्ति, एषः कः इति एव न जानन्ति ते। तदा पृच्छन्ति, भवान् कः अस्ति, भवान् तु आवयोः पुत्रः नास्ति इति वदन्ति। तदा दशरथः वदति, अहं तु अयोध्यायाः राजा अस्मि, मम दोषकारणात् भवतः पुत्रः श्रवणकुमारः मृतः इति सूचयति। तत् श्रुत्वा कोपेन तौ राजा दशरथस्य कृते शापं यच्छतः, भवानपि पुत्रस्य वियोगकारणेन मरणं प्राप्नोतु इति शापं यच्छतः। अतः एव अग्रे यदा रामः वनवासं प्रति गच्छति, तदा पुत्रस्य रामस्य वियोगकारणात् दशरथः मरणं प्राप्नोति। तर्हि ज्ञातवन्तः खलु बालाः, दशरथः शापग्रस्तः कथं जातः इति? दशरथस्य पुत्रोत्पत्तिः कथं जाता इति अग्रिमे भागे वयं पश्यामः। धन्यवादः। Enjoy more stories by like